बहिष्कावशस्तोऽपि मदनाजनन्यं गुणोतीति लङ्कापतिमन्दमन्दम् गिरिश्चापि निर्विद्ययते शराबो नदीशामदौल्यते मन्दमन्दम् अभोक्ति दिशंभागधेयं यशानं विदागे ईशारा पुरुषते मन्दमन्दम् अभोक्ति दिशंभागधेयं यशानं विदागे ईशारा पुरुषते मन्दमन्दम् तदेव परिपूर्ण गणचलिका संगीत गणचलिका मध्ये भेदः कः तर्हि संगीतमध्ये संगीतमस्ति गीतम् इति उत्पत्ति दृष्ट्वा गीतम् इति पदं व्यापकं भवति तथा च विभिन्नसंस्कृत विविधशैल्याः विधाय च संस्कृतरचना